निद्रायत्तम् सुखम् दुःखम् पुष्टिः कार्यम् बलाबलम् वृषताम् क्लीबता ज्ञानमज्ञानम् जीवितस्य च अकालेति प्रसङ्गाच्च न च निद्रा निषेविता सुखायुषी परा कुर्यात् कालरात्रिरुवा परा रात्रौ जागरणम् रूक्षम् स्निग्धम् प्रस्वपनम् दिवा अरूक्षमनभिष्यन्ति त्वासीनप्रचलायितम् ग्रीष्मे वायुजयादानरौक्षरत्रल्पभावत दिवा स्वप्नो हि तुन्यस्मिन् कफपित्तकरोहि स मुक्त्वा तु भाष्ययानाध्वमद्य स्त्रीभारकर्मभिः क्रोधशोकभयैः क्रान्तान् श्वासहिध्वातिसारिणा वृद्धबालाबलक्षीणा क्षततृशूलपीडितान् अजीर्ण्यभिहतोन्मत्तान् दिवा स्वप्नोचितानपि धातुसल्प्यम् तथा ह्येषाम् शैष्माचाङ्गानि पुष्यति बहुवेदः कफास्वप्यो स्नेहनित्याश्च नाहनि विषार्तः कण्ठरोगी च नैव जातु निशास्वपि अकालशयनन्मोहज्वरस्तैनित्यवीनसाः शिरोरुक्षोभहृल्लासः स्रोतोरोधाग्निमन्दताः तत्रोपवासवमनः स्वेदनावनमौषधम् योजयेदतिनिद्रायाम् तीक्ष्णम् प्रच्छर्दनाञ्जनम् नावनम् लङ्घनम् चिन्ताम् व्यवायम् शोकभीकृध एभिरेव च निद्राया नाशः श्लेष्मादिसंशयाल् निद्रानाशादङ्गमर्दशिरो गौरवजृम्भिकाः जाल्यग्लानि भ्रमापकृतितन्द्रा रोगाश्च वातजाः यथा कालमतो निद्राम् रात्रौ सेपेत साल्म्यत असाल्म्याज्जागरादर्थम् प्रातः स्वप्यादभुक्रवान् शीलयन्मन्दनिद्रस्तु क्षीरम् मद्यम् रसान्दधि अभ्यङ्गोत्वर्तनस्नानमूर्धकर्णक्षिमर्दनम् कान्ताबाहुलताश्लेषो निर्वृतिः कृतकृत्यता मनोनुकूला विषयाः कामम् निद्रासुखप्रदाः ब्रह्मचर्यरतेर्ग्राम्यसुखनिःस्पृहचेतसः निद्रासन्तोषतृप्तस्य स्वङ्कालम् नातिवर्तते ग्राम्यधर्मे त्यजेन्नारीमनुक्राणाम् रजस्वलाम् अप्रियामप्रियाचाराम् दुष्टसङ्कीर्णमेहनाम् अतिस्थूलकृशाम् सूताम् गर्भिणीमन्ययोषितम् वर्णिनीमन्ययोनिम् च गुरुदेव नृपालयम् चैत्यश्मशानायतनचत्वरम्बुजदुष्पथम् पर्वण्यनङ्गम् दिवसम् शिरो हृदयताडनम् अत्याशितो धृतिः क्षुद्वन् दुःस्थितङ्गः पितासितः बालो वृद्धुन्यवेदर्थः त्यजिद्रोगी च मैथुनम् सेवेत कामतः कामम् तृप्तो वाजीकृताम् हिमेः त्रिहाद्वसन्तशरदोः पक्षाद्वर्षनिदाघयोः भ्रमक्रमोरुदौर्बल्यबलधात्युन्द्रियक्षयाः अपर्वमरणम् यस्यादन्यथा गच्छतस्त्रियम् स्मृतिमेधायुरारोग्यपुष्टिन्द्रिययशो बलैः अधिकामङ्गजरसो भवन्ति स्त्रीषु संयताः स्नानानुलेपनहिमानिलखण्डखाद्यशीतम्बुदुग्धरसयूषसुरा प्रसन्नाः सेवेत चानुशयनम् वपुषौ रसस्य तस्यैव माशु वपुषः पुनरेति धाम्ना श्रुतचरितसमृद्धे कर्मदक्षे दयालौ भुषजि निरनुबन्धम् देहरक्षाम् निविश्य भवति विपुलतेजस्वस्थकीर्तिप्रभाव स्वकुशलफलभोगी भूमिपालश्चिरायुः इत्यष्टाङ्गर्वे सूत्रस्थाने 7मोऽध्यायः।